जय जगन्नाथ। सर्वेभ्यो नमो नमः। मम नाम सीमा। अहं शिक्षाशास्त्री द्वितीयवर्षस्य छात्रा अस्मि। मम विषयः अस्ति पर्यावरणशिक्षणे आधुनिकविधयः। पर्यावरणं, प्रथमतः पर्यावरणं किम् अस्ति? अस्माकं परितः यत् आवरणम् अस्ति तदेव पर्यावरणम्। अतः तस्य संरक्षणं किमर्थम् आवश्यकम्? किमर्थम् आवश्यकं? यतोहि उच्यते यत् मनुस्मृतौ महाभारते उच्यते धर्मः रक्षति रक्षितः। अर्थात् यः धर्मस्य रक्षां करोति धर्म तस्य एव रक्षां करोति। अतः अस्माकं धर्मः कः? अस्माकं कर्म एव अस्माकं धर्मः। कर्म किमस्ति? यत् वयं सर्वे प्रकृतिकुक्षौ एव निवसामः। प्रकृत्याम् एव यत् फलानि सन्ति, यत् किमपि वस्तूनि सन्ति तत्तु अस्माकं कृते एव सन्ति। अतः प्रकृत्याः संरक्षणेन एव अस्माकं संरक्षणं भविष्यति। इदानीं वयं सर्वे गच्छामः यत् पर्यावरणशिक्षणं किम्? पर्यावरणशिक्षणम् अस्ति पर्यावरणस्य सुरक्षायाः विषये यत् किमपि ज्ञानं भवति। कीदृशं ज्ञानं भवति? ज्ञानं भवति पर्यावरणस्य सुरक्षायाः प्रति सचेतनता, जागरूकता। कथं तस्य ज्ञानस्य कार्यान्वयनम् अस्माकं जीवने भविष्यति तदेव पर्यावरणशिक्षणम् इति। ततः परं पर्यावरणशिक्षणस्य विधयः। पर्यावरणशिक्षणस्य सामान्यरूपेण विधिद्वयं स्तः, यथा औपचारिक अनौपचारिक च। अनौपचारिके तु बहवः आगच्छन्ति। ततः परं सामान्यतया पुनः द्विविधं भवति, यथा पारम्परिकविधयः आधुनिकविधयः चेति। तर्हि मम विषयः अस्ति पर्यावरणस्य आधुनिकविधयः। आधुनिकविधिषु प्रथमतः आगच्छन्ति प्रायोजनविधिः, ततः परं निरीक्षणविधिः, ततः परम् आगच्छन्ति निरीक्षिताध्ययनविधिः, समस्यासमाधानविधिः, ततः परं वादविवादविधिः, ततः परम् आगमनात्मक निगमनात्मक विधिः च। एते सर्वे विधयः नवीन वा आधुनिक वा अर्वाचीनविधयः सन्ति। एते सर्वे विधयः तु पूर्वे एव ऋषिपरम्परायाः आसीत्, परन्तु तस्य आचरणं कार्यान्वयनम् एव भवति आधुनिकविधयः इति। तस्मिन् मध्ये प्रायोजनविधिः का अस्ति? प्रायोजन इत्युक्ते प्रकृष्टरूपेण योजना। कस्मिन् विषये भवति सा योजना? पर्यावरणस्य सुरक्षायाः विषये। तर्हि तत्र किं करणीयम् अस्माभिः छात्रैः च? यत् प्रायोजनविधिः अस्ति तत् अस्ति प्रोजेक्ट् मेथड् इति। आङ्ग्लभाषायां ताम प्रोजेक्ट् विधि इति उच्यते। यस्मिन् शिक्षकः छात्रान् पूर्वमेव सूचयति यत् ये वेस्ट् अस्माकं परिवेशे ये वेस्ट् सामग्र्यः सन्ति तेषां कथं व्यवहारं करणीयं, वेस्ट् आफ् वेस्ट् इत्यस्य कथं व्यवहारं करणीयं, तस्मात् एव अस्माकं पर्यावरणस्य सुरक्षा भविष्यति। एतद् एव अस्ति पर्यावरणशिक्षणे प्रायोजनविधिः इति। ततः परम् अस्ति समस्यासमाधानविधिः। समस्यासमाधानविधिः का अस्ति? समस्या यदा मानवानाम् आवश्यकता भवति तदा एव समस्या आगच्छति। अतः उच्यते
सम आवश्यकता एव अस्ति आविष्कारस्य जननी इति। अतः यावत् पर्यन्तम् अस्माकम् आवश्यकता न वर्तते तावत् पर्यन्तं वयं सर्वे पर्यावरणस्य महत्त्वस्य ज्ञानम् अस्माभिः न भवति। अतः एतदेव अस्ति समस्या समाधानं वयं सर्वे गुणवत्तापूर्णजीवनं कथं जीवामः, गुणवत्तापूर्णं जीवनं, गुणवत्तापूर्णं व्यक्तित्वं, गुणवत्तापूर्णं पर्यावरणं, परिवेशः यत् किमपि भवति तद् गुणवत्तापूर्णं भवेत् इति तस्मिन् विषये एव अस्ति समस्या समाधानविधिः। ततः परम् अस्ति निरीक्षणविधिः। निरीक्षणविधिः का अस्ति? निर्दिष्टरूपेण ईक्षणम् अस्ति निरीक्षणविधिः। निर्दिष्टरूपेण ईक्षणं कं प्रति अस्ति? तर्हि धन्यवादः।